नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये सार्वजनीनशास्त्रप्रस्थानस्य आधारशिलास्थापकः साम्यवादी प्रबोधकः सैद्धान्तिकश्च श्री एम् बी परमेश्वरन् महोदयः दिवङ्गतः। 92 वयस्कस्य महोदयस्य अस्य भौतिकदेहसंस्करणं बुधवारे पारम्यकाव् शान्तिघट् श्मशाने केन्द्रराज्यसर्वकार बहुमानपुरस्सरं कृतवान् च। मोस्को शास्त्रकेन्द्रात् आणवगवेषणे विद्यावारिधि बिरुदं सम्पादितः अयं भारतराष्ट्रे भाभा अटोमिक् गवेषणकेन्द्रात् शास्त्रज्ञपदव्यां प्रवर्तमानश्च आसीत्। शास्त्रसाहित्यपरिषत् संघस्य नेतृत्वस्थाने अवरूढः सः धूमरहितचुल्लिका सम्पूर्णसाक्षरता यज्ञं जनकीय आसूत्रणप्रभृतिषु कर्ममण्डलेषु अग्रणी इव अवर्तत। चतुर्लोकस्वप्नं याथार्थ्यं च इति ग्रन्थरचनायाः सैद्धान्तिकचर्चायाः अन्ते 33 वर्षाणि CPM वामदलसङ्घः येन महोदयं दलात् निष्कासनं कृतवान् च। कैरळीभाषायां 40 अधिकग्रन्थाः 300 लेखनानि आङ्ग्लेयभाषायां 15 पुस्तकाश्च महोदयेन अनेन रचिताः आसन्। कालहरणപ്പെടാത്ത സ്വപ്നങ്ങൾ इति स्वात्मकथां च सः रचितवान् खलु। आदराञ्जलयः। 25 वर्षकालं सिरिया राष्ट्रस्य एकछत्राधिपतिरूपेण राष्ट्रम् अराजकत्वे नीत्वा स्थानभ्रष्टः भूतपूर्व अध्यक्षः बाशर् अल् असद् महोदयः अस्य असान्निध्ये राष्ट्रस्य सर्वोच्चन्यायालयः मृत्युदण्डविधिः अदात्। रष्याराष्ट्रे राजनैतिकाभये वसतः अस्य असान्निध्ये एव मृत्युदण्डविधिः। अस्य कनिष्ठभ्राता भूतपूर्वसैनिकमेधावी महेर् अल् महत् महोदयश्च सर्वोच्चन्यायालयेन व्यवहारे मृत्युदण्डः विधितः अस्ति। 14 वर्षाणि यावत् दैर्घ्ययुक्ते आभ्यन्तरयुद्धे लक्षशः जनाः मृताः व्रणिताश्च आसन्। सिरिया राष्ट्रे सर्वत्र जनाः विधिप्रस्तावं श्रुत्वा नगरग्रामेषु आह्लादप्रकटनानि नयन्ति स्म। धन्यवादः।